सार परमाद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। ॐ शान्तिः शान्तिः शान्तिः। उपसर्गरहितात् आकारान्तात् धातोः कर्मणि उपपदे सति क प्रत्ययः स्यात् इति क प्रत्ययस्य विचारं वयं कृतवन्तः। तथैव मूलविभुजादि गणपठितेभ्यः शब्देभ्यः कृते शब्देभ्यः इत्युक्ते शब्दानां सिद्ध्यर्थं क प्रत्ययः विधातव्यः इति वार्तिककारेण उक्तम्। अत्र क प्रत्ययः कर्तव्यः। मूलानि विभुजति इति मूलविभुजः। यदि एतद् वार्तिकं न स्यात् तर्हि अत्र कः प्रत्ययः स्यात्? कर्मण्यन् इति सूत्रेण अत्र अण् प्रत्ययः भवेत्। किन्तु अण् प्रत्यये सति मूलविभोज इति रूपं भवेत्। मूलविभुज इति रूपम् अपेक्षते। अतः अत्र एतेषां शब्दानां सिद्ध्यर्थं क प्रत्ययः कर्तव्यः इति वार्तिकारेण उक्तम्। अग्रे ट प्रत्ययविधानाय सूत्रं वर्तते चरेष्टः। चरेः पंचमी विभक्तेः एकवचनं, टः इति प्रथमा विभक्तेः एकवचनं। चरेः चरगतौ धातोः इक् निर्देशः वर्तते। इक्ष्तिपौ धातुनिर्देशे धातुः उच्चारणाय इक् प्रत्ययः भवति, अष्टिप प्रत्ययः भवति। चर धातोः, चरि इत्युक्ते चर धातुः। इक् प्रत्ययः यदा क्रियते तदा तस्य अर्थः धातुरेव भवति। चरिः इत्युक्ते चर धातुः। तस्य पंचमी विभक्ति एकवचनं चरेः। चर धातोः टः प्रत्ययः स्यात् कदा? अधिकरणे उपपदे। अधिकरणे उपरिष्टात् सूत्रात् अधिकरणे इत्यस्य अनुवृत्तिर् आगच्छति पदस्य। अधिकरणे उपपदे सति यथा पूर्वं कर्म उपपदम् आसीत् न वा, अत्रापि कर्मणि इत्यस्य अनुवर्तनं तु वर्तते एव, किन्तु अधिकरणे इति विशेषं पदम् अत्र आगतं। तेन कर्मणि इति सामान्यं यत् पदम् अनुवर्तितं भवति तस्य बाधः भवति। अधिकरणे पदे आगते सति यत् सामान्यं कर्मणि इति अनुवृत्तं पदम् अधिकृतं पदं तस्य बाधः भवति, निवृत्तिर्भवति, तस्य अन्वयः न भवति। अधिकरणे उपपदे सति चर धातुः ट प्रत्ययः स्यात्। यथा कुरुषु चरति। कुरु देशविशेषः वर्तते, कुरुदेशः। देशवाचकाः ये शब्दाः तेभ्यः प्रायेण बहुवचनं भवति। मद्राः, कलिङ्गाः, उत्कलाः, बहुवचनस्य प्रयोगः। तेन कुरुषु इत्यत्र बहुवचनं भवति। कुरुषु चरति, कुरुदेशे यः विचरणं करोति। कुरुषु चरति इति विग्रहे चर धातोः ट प्रत्ययः भवति। अलौकिक विग्रह कीदृशः भवति अत्र? कुरु सुप्। अलौकिक विग्रह कुरु सुप् चर ट इति स्थितिः। ट प्रत्ययस्य अकारो अवशिष्यते। तदनन्तरम् अत्र कार्यं किमपि नास्ति अन्यत्। चर धातोः ट प्रत्यये कृते सति गुणादिकं किमपि कार्यं न भवति, न गुणकार्यं न वृद्धिकार्यं, किमपि कार्यं नास्ति। केवलम् अप्रत्ययस्य योजना कर्तव्या भवति। योजनायां सत्यं चर इति कृदन्तं जातं, तस्य उपपदेन सह समासः भवति वा उपपदस्य तेन सह समासः भवति। कुरु सुप् चर, कुरु सुप् चर।
इत्यत्र समासे सति उपपदमतिं सूत्रेण समासे सति सर्वस्य प्रातिपदिक संज्ञा भवति। प्रातिपदिक संज्ञकस्य सुप प्रत्ययस्य लुक् भवति। कुरु चर इति स्थितिः। किं तस्य प्रातिपदिक संज्ञा इतोपि वर्तते एव एकदेश विकृतमनन्यवत् इति परिभाषया कुरु चर इति प्रातिपदिकं जातम्। अग्रे सुप्रत्यये कृते सति कुरु चरः इति भवति। तथैव निशायां चरति इति निशाचरः। ये रात्रौ विचरन्ति जनाः वा अन्ये अपि ते निशाचरपदवाच्याः भवन्ति। रात्रौ खादन्ति, सर्वः व्यवहारः येषां रात्रौ भवति, ते निशाचराः इति उच्यन्ते। खेचराः, खे चरन्ति इति खेचराः। तत्र सप्तम्याः अलुग् भवति। कृतिबहुलं तत्पुरुषे कृतिबहुलं। कृदन्ते उत्तरपदे सति तत्पुरुषसमासे बाहुल्येन लुक् भवति सप्तमी विभक्तेः। तत्र खेचर कुत्रचित् न भवति लुक्। खेचरति इति खेचरः। रात्रौ चरति इति रात्रिचरः इति अभवत् सूत्रम्। अग्रे भिक्षा सेना आदाय एतेषु उपपदेषु सत्सु अपि धातोः ट प्रत्ययविधानाय सूत्रमग्रिमं प्रवर्तते। किन्तु एतानि अधिकरणकारकाणि भवेयुः इति न। भिक्षा इति अधिकरणात्मकं कारकं भिक्षायां चरति इति नास्ति। अत्र सुबन्तं भवेत् केवलं। भिक्षा इति उपपदं भवेत्, सेना इति उपपदं भवेत्, आदाय इति उपपदं भवेत्। अधिकरणे इत्यस्य पदस्य अनुवृत्तिरत्र न भवति। सुपि अत्र कर्मणि इति पदस्य अपि अधिकारः वर्तते, सुपि इति पदस्य अपि अधिकारः वर्तते। यत्र कर्म उपपदं न भवितुं शक्नोति तत्र सामान्यरूपेण सुबन्तम् उपपदं सुबन्ते उपपदे सति। कस्मिन् सुबन्ते? भिक्षा इति सुबन्तम् उपपदं, सेना इति सुबन्तम् उपपदम्, आदाय इति सुबन्तम् उपपदं। सुबन्तम् इत्युक्ते कापि विभक्तिः तत्र भवेत् या तत्र सम्यक् अर्थकरणाय अनुकूला, तस्याः विभक्तेः अत्र प्रयोगः कर्तव्यः उपपदे। भिक्षा सेना दायेषु च, भिक्षा सेना दायेषु सप्तमी विभक्तेः बहुवचनं च इति अव्ययम्। चकारेण ट प्रत्ययस्य अनुवृत्तिः क्रियते तथा च चरेः सम्पूर्णं सूत्रमत्र अनुवर्तते। प्रकृते 17 सूत्रे चरेष्टः इति सम्पूर्णं सूत्रम् अनुवर्तते। सर्वस्य सूत्रस्य अनुवृत्तिर्भवति। अर्थः भवति भिक्षा सेना आदाय इति एतेषु अन्यतमे उपपदे सति, कस्मिंचित् उपपदे सति एतेषु त्रिषु किंचित् यदि उपपदं वर्तते चेत् चर धातोः ट प्रत्ययः स्यात्। भिक्षा सेना आदाय इति तेषां विचारं वयं कुर्मः एव इदानीं। यदा भिक्षाचर, अत्र विग्रहवाक्यं कथं? भिक्षायै चरति, भिक्षार्थं चरति विचरति यः इतस्ततः भिक्षार्थं। भिक्षा इत्युक्ते उदरपूर्त्यर्थं भोजनादिकं, तस्य कृते यः विचरति। धनार्जनाय यः विचरति स भिक्षाचरः न भवति। भिकारी इति वयं वदामः, ये याचन्ते ते भिक्षुकः इति, किन्तु वस्तुदृष्ट्या भिक्षा तु वयं न वदामः। अत्र अद्य तत्र भिक्षा वर्तते। सन्यासिनः किं कुर्वन्ति? भिक्षौषधिं भुज्यताम्। भिक्षारूपी या औषधी वर्तते तस्याः एव सेवनं कुर्वन्ति। भिक्षा इत्युक्ते भोजनं। भिक्षार्थं चरति, भिक्षायै चरति, भिक्षाङ्गे चर ट। केन सूत्रेण ट प्रत्यय भवति? चरेष्ट। भिक्षा सेना दायेषु च इति प्रकृतेन सूत्रेण ट प्रत्यय भवति।
चरेष्ठः सूत्रेण किमर्थं न भवति? अधिकरण उपपदे तत्र अधिकरणात्मकम् उपपदम् अपेक्षते। अन्यत् विभक्त्यन्तम् उपपदं भवेत्, अन्यत् कारकात्मकम् उपपदं भवेत् चेत् चरेष्ठः सूत्रेण ट प्रत्ययः न भवति। भिक्षार्थं चरति, अत्र भिक्षाङ्गे चरट ट प्रत्ययस्य अकारावशिष्टः चर धातुना सह तस्य योगे सति चर इति कृदन्तं जातं। तेन सह भिक्षाङ्गे इति उपपदस्य समासे सति प्रातिपदिक संज्ञकस्य सुपः लुक् भवति गे प्रत्ययस्य। लुकि सति भिक्षाचर इति प्रातिपदिकं प्रथमा विभक्तौ भिक्षाचरः, भिक्षार्थं चरति इति भिक्षाचरः। तथैव सेनायां चरति, सेना मध्ये यः प्रविशति, चरति विचरति, सः सेनाचरः। तत्र ईषद्विचारः कर्तव्यः। यतः यदि चरेष्ठः इति सूत्रेणैव अत्र ट प्रत्ययः स्यात् तर्हि सेनापदस्वीकारस्य किं प्रयोजनं? भवतु तथैव सेनार्थं चरति, सेना प्राप्ता भवेत् एतदर्थं यः विचरति सः सेनाचरः भवेत्। यथा भिक्षाचरः वर्तते तथैव सेनायाः कृते अपि यः विचरणं करोति सः सेनाचरः। चतुर्थ्यन्तं कृत्वा सेनायै चरति इति सेनाचरः, सेनायाः चरति इति सेनाचरः, सेनासे इति पञ्चम्यन्तं कृत्वापि किं तत्र कर्तुं शक्यते। सेनायां चरति इति भवेत् चेत् अस्य सूत्रस्य आवश्यकता न तिष्ठेत्। गतसूत्रेणैव अत्र ट प्रत्ययः भवेत् चेत् प्रकृतसूत्रे सेना पदग्रहणस्य किं प्रयोजनं? यदि तस्य पदस्य व्यर्थता आगच्छेत्। अतः सेनायै चरति इति सेनाचरः। वा सेनां चरति, यथा ग्रामं गच्छति, अस्य अर्थः कः भवति? गांव में जाता है भवति न? ग्रामं चरति इत्युक्ते गांव में जाता है। तथैव सेनां चरति इत्युक्ते सेनायां यः विचरणं करोति। अत्र चर धातोः कर्मण कृत्वापि अत्र ट प्रत्ययः न प्राप्तः। सेनां चरति इति सेनाचरः इति। चर गति भक्षणार्थ सेना में चरता है तो अधिकरणं किं तत्र द्वितीयान्तं भवति, ततोपि प्रयोगः तथैव भवति। ग्रामं गच्छति, अस्य अर्थः कः? गांव को जाता है। गांव को जाता है, गांव में जाता है इति अपि भवति न वा? वयं वदामः अहं ग्रामं गच्छामि, मैं गांव में जा रहा हूँ। हम गृहं गच्छामि, अर्थः वर्तते मैं घर में जा रहा हूँ इति अर्थः भवति तत्र। तथैव सेनां चरति इत्युक्ते सेना में विचरण करता है। वा सेनायै चरति एतम् अर्थम् अहम् उक्तवान् एव। अथवा अचर धातु अर्थः भवति भक्षणं, सेनां यः भक्षयति सेनाचरः। कुम्भकर्णः वर्तते, सः किं कृतवान्? युद्धं न किमपि तस्य, सः तु भक्षणमेव कृतवान् आसीत्, कुर्वन् आसीत्। बहूनां वानराणां सह यथा किं लघवः मशकः भवेयुः तथैव सर्वे वानराः तस्य दृष्ट्या आसन्। सः पर्वतप्रायः, अन्ये सर्वे मशकतुल्याः। एकसः एव हस्तेन गृहीत्वा किं 50 वा 100 वानराः एकसः एव तस्य मुष्टिकायाम् आगच्छन्ति स्म। अनेन प्रकारेण कृते सति खादति स्म इत्थं। यथा दाक्षिणात्याः जनाः ओदनं खादन्ति, गोलकां कृत्वा वर्तुलाकारं कृत्वा तथैव प्रक्षिपन्ति मुखे। कुम्भकर्णः किं कृतवान् आसीत्? सेनां चरन् आसीत्, भक्षयन् आसीत्। सेनां चरति भक्षयति इति सेनाचरः। यदा सः सेनां भक्षयति तदा सैनिकानां हस्ते
आयुधाः हम्म। तस्य पाचनं सः कथं करोति? सः तु राक्षसः, तस्य कृते किं, सः सर्वं पाचयितुं समर्थः आसीत्। आ? वा तत् ईषदिषत् सः निष्कासं तस्य कृतवान् स्यात् तस्मिन् काले, न भवेत् चेदपि तथैव सः आसीत्। अग्निः एव यस्य उदरे वर्तते सः सर्वं पाचयितुं समर्थः आसीत्। वरदानमेव तत्र, यदि अपक्व वानराणां स भक्षणं कर्तुं समर्थः वर्तते, तदपि एतासां किम् एतावद् मात्रायां, तर्हि तत्तु एकम् अलौकिकम् एव इति स्वीकर्तव्यं न वा? ईषत् काचित् विशिष्टा शक्तिः तस्मिन् आसीत्, अतः स सर्वं भक्षयितुम् अस्थिनामपि पाचनं करोति। सर्वं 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 तत्र ये किं वर्तते मांसाहारिणः ते तु पाचयन्ति एव, तेषां तथैव जठराग्निः विचित्रः वर्तते, विलक्षणः वर्तते। तस्य तु इतोपि विलक्षणः आसीत्। स तथैव एकवारं जागर्ति स्म चेत् किं तत्र लघुग्रामः भवेत् कदाचन, 500 वा 1000 एतावत् संख्यकाः जनाः यत्र निवसन्ति, तं सर्वं ग्रामं स एकवारमेव खादति स्म। तर्हि तस्य भक्षणं कियत् स्यात् इति एतत् चिन्तनीयं, सर्वं चिन्तयति स्म। तदीषदिषत् किं तत्र शस्त्रैः किं भवेत् तस्य किम्, अस्तु सः तु भिन्नः विषयः। सेनां चरति, सेनां भक्षयति इति अपि अर्थः भवेत्, वा सेनां चरति इत्युक्ते सेनायां प्रविशति अयमपि अर्थः भवेत्, अथवा सेनायै चरति, सेनार्थं विचरति। विचर धातु अर्थ किं भवति? विचरणं। विचरणम् इत्युक्ते प्रवेशकरणमेव तस्य अर्थः। प्रवेशकरणम् इति अर्थः वर्तते चेत् अत्र अकर्मको धातुर्भवति अस्मिन् अर्थे, विचरणार्थे। अयं धातु यथा किं भवति, सिंहः वने विचरति, तत्र कर्म न वर्तते, किन्तु तत्र यः देशः वर्तते तस्यैव कर्मसंज्ञा भवति। तदेकं वार्तिकं वर्तते न वा? दिक् देश नहीं, तत्र कालः दिक् गन्तव्यो ध्वा कर्म इति वाच्यम्। अकर्मक धातुभिर्योगे देशः कालो गन्तव्यो ध्वा च कर्म इति वाच्यं, कर्मसंज्ञकः इति वाच्यम्। अकर्मक धातूनां योगे सति यः देशः भवति तस्य कर्मसंज्ञा भवति, कालः कालस्यापि कर्मसंज्ञा भवति, गन्तव्यो ध्वा भावो गन्तव्यो ध्वा च भावः अपि वर्तते, गन्तव्यः मार्गः तस्यापि कर्मसंज्ञा भवति इति कारकप्रकरणे वर्तते। अकर्मक धातुर्योगे देश कालो भावो गन्तव्यो ध्वा च कर्म इति वाच्यम्। अनेन वार्तिकेन अत्र किं भवति, यत् देशः वर्तते, यस्मिन् देशे सः विचरति तस्य देशस्यैव कर्मसंज्ञा भवति। कर्मसंज्ञत्वात् अत्र द्वितीया विभक्तिर्भवति। सेनां चरति, विचरति इति सेनाचरः इत्युक्ते सेना मध्ये यः विचरणं करोति स भवति सेनाचरः। चर धातु कर्मकः भवति कस्मिंश्चित् अर्थे, अर्थभेदे सति किं सकर्मकः धातुरपि अकर्मकः भवत्येव। श्लोकम् अहमुक्तवान् अस्मि पूर्वं। धातुः अर्थान्तरवृत्तेः, धात्वर्थेनोपग्रहात् उपसंग्रहात् प्रसिद्धेरविवक्षातः भवन्त्यकर्मिकाः क्रियाः। प्रसिद्धे अविवक्षातः धातु अर्थान्तरवृत्ते, अन्यस्मिन् अर्थे यदि धातोः प्रयोगः भवति तदा सः धातु अकर्मकोऽपि भवति। चर धातुः प्रवेश अर्थः भवेत् तर्हि सः धातुः अकर्मकः भवति। तथा च कर्म न वर्तते ततोपि
तत्र यः देशः वर्तते तस्यैव कर्मसंज्ञा भवति। कर्मसंज्ञकत्वात् तत्र द्वितीयाविभक्तिर्भवति। द्वितीयाविभक्तिः तत्र अधिकरणकारकं न वर्तते, तेन अत्र पूर्वसूत्रेण ट प्रत्ययः न प्राप्तः, अनेन सूत्रेण विहितः। सेनां चरति इति सेनाचरः इति अर्थः। तृतीयं वर्तते अत्र आदाय। आदाय इति किमस्ति? तत् सुबन्तं तिङन्तं वा? आदाय न सुबन्तमिति मन्तव्यं भवति। ल्यप् प्रत्यये कृते सति तस्य अव्ययसंज्ञा त्वातो सुनकसुनः इति सूत्रेण अव्ययत्वात् अव्ययादाप्सुपः सूत्रस्य सुप् प्रत्ययस्य लुक् जातः अस्ति। एतदस्ति पदम्। आदा इति ल्यबन्तम् आङ् उपसर्गपूर्वकात् डुदाय दाने धातोः अत्र ल्यप् प्रत्ययः अभवत्। पूर्वं क्त्वा समानकर्तृकयोः पूर्वकाले सूत्रेण क्त्वा प्रत्ययः, तस्य च क्त्वा प्रत्ययस्य स्थाने समासे नय पूर्वो त्वो ल्यप्। नय भिन्नं यदि तत्र उपपदं स्यात् तर्हि पूर्वपदं स्यात्, तर्हि एतादृशे समासे क्त्वा प्रत्ययस्य स्थाने ल्यप् प्रत्ययः भवति। ल्यप् प्रत्यये कृते सति किं भवति? आदाय इति स्थिति। आदाय ल्यप् प्रत्ययस्य य अवशिष्यते, आदाय इति भवति ल्यबन्तं ल्यप् प्रत्ययान्तम्। आदाय इत्युक्ते गृहीत्वा, आदाय गृहीत्वा, आदाय चरति गृहीत्वा विचरति, विचरणं करोति इति ये वर्तते साधवः, फक्कड पदवाच्याः साधवः, एते किं स्वस्य यानि वस्तूनि तानि सर्वाणि गृहीत्वा एव विचरन्ति न वा? यत्र तत्र गच्छन्ति तत्र सर्वं स्ववस्तु गृहीत्वा एव विचरन्ति, तावदेव स्थापयन्ति। येन वयम् इतस्ततः गन्तुं सक्षमाः भवामः। आदाय विचरन्ति एते, विचरन्ति न वा? आदाय गृहीत्वा चरन्ति। द्रव्यं दक्षिणादिकं भवतु वा अन्यत् अन्यत् यत् किमपि आवश्यकं तद् गृहीत्वा विचरति। कश्चन प्रवासी वर्तते, वयमेव यात्रायां गच्छामः, चतुर्धाम्नां यात्रां कुर्मः हिमालयस्य, तदा तत्र अस्माकं यानि वस्तूनि तानि गृहीत्वा एव वयं विचरामः न वा? आदाय चरति इति विग्रहवाक्यं। चर धातोः प्रकृतेन सूत्रेण ट प्रत्ययः भवति। प्रातिपदिकम् आदाय चर, प्रथमाया एकवचने आदाय चरः, गृहीत्वा विचरति इति आदाय चरः। ज्ञातम्? अलौकिक विग्रह कैसे होगा? अलौकिक विग्रह तथैव आदाय चर ट। आदाय इत्यस्मात् अनन्तरं प्रत्ययः न कर्तव्यः, तस्य पूर्वमेव लुक् अभवत्। अव्ययादाप्सुपः सूत्रेणैव लुक्। पुनः प्रत्ययस्य कल्पनां कृत्वा तस्य निवृत्तिकरणं न समीचीनं। यथा अव्ययभावसमासे कुत्रचित् उपसर्गं वर्तते, यथा किं वर्तते तत्र कृष्णस्य समीपम्, अलौकिकविग्रहवाक्यं कथं दीयते तत्र? कृष्णङ्गस् उप, कृष्णङ्गस् उप, उप इति अनन्तरं विभक्तिः न प्रयुज्यते। तस्य उपशब्दस्य किं भवति? निपात संज्ञा भवति। चादयो सत्वे प्रादय, प्रादय इति सूत्रेण, प्रादय सूत्रेण निपातः संज्ञा भवति। तेन अव्ययादाप्सुप किं तत्र वर्तते स्वरादिनिपातम् अव्ययं सूत्रेण पुनः अव्ययसंज्ञा भवति। अव्ययत्वात् सुपः लुक् पूर्वमेव जातः। अतः अव्ययेन सह यदि कुत्रचित् समासः क्रियते तत्र अव्ययपदात् सुप् विभक्तिः न लिख्यते अलौकिक विग्रहवाक्ये। अतः आदाय चर ट इति विग्रहवाक्यम्। अग्रे क्री धातोः ट प्रत्ययविधानाय सूत्रं वर्तते। क्रियो हेतु ताच्छील्यानुलोमेषु, क्रियो हेतु ताच्छील्यानुलोमेषु, क्रियः पंचमी विभक्तेः एकवचनं, हेतु ताच्छील्यानुलोमेषु सप्तमी विभक्तेः बहुवचनम्।
मुझे आदाय चरम समास किस सूत्र से होगा? तेन अत्र उपपदं तु अस्ति एव, आदाय इति उपपदं वर्तते, उपपदमतिङ् इति सूत्रेणैव समासः। हेतु ताच्छिल्यानुलोम्येषु, हेतुश्च ताच्छिल्यञ्च आनुलोम्यञ्च, हेतु ताच्छिल्यानुलोम्याः लोम्यानि तेषु हेतु ताच्छिल्यानुलोम्येषु। यथा भिक्षासेनादायेषु तत्र इतरेतरद्वन्द्वः, अत्रापि इतरेतरद्वन्द्वः। एतदेव अत्र या सप्तमी वर्तते उपपदे नास्ति सा। भिक्षासेनादायेषु तत्र उपपदे सप्तमी, किन्तु अत्र उपपदं न वर्तते। एते अर्थाः यदि गम्यमानाः, एतेषाम् अर्थानां यदि बोधनं कर्तव्यं, तदा क्री धातुः ट प्रत्ययः स्यात् इति अनेन सूत्रेण विधीयते। सर्वत्र सप्तमी विभक्तिं दृष्ट्वा तद् उपपदं वर्तते इति कल्पना न कर्तव्या, इति विचारः न कर्तव्यः। तस्मिन् अर्थे अपि भवति, हेतु अर्थे, ताच्छिल्यार्थे, अनुकूलतार्थे क्री धातुः ट प्रत्ययः स्यात् इति सूत्रेण विधीयते। हेतुः, हेतु इत्युक्ते कारणं। तस्य शीलं तच्छीलं, तस्य भावः ताच्छिल्यं, ताच्छिल्यम् इत्यस्य अर्थः भवति स्वभावः, तत्शीलता। स्वार्थे एव तत्र षै प्रत्यये कृते सति शीलमेव भवति ताच्छिल्यं, स्वभावः। शील इत्युक्ते स्वभावः। स्वभावः अर्थः यदि गम्यमानः वर्तते, स्वभाव अर्थस्य यदि बोधनं कर्तव्यं चेत् क्री धातुः ट प्रत्ययः कर्तव्यः इति सूत्रेण विधीयते। तथा च आनुलोम्यम्, अनुलोम्नः भावः आनुलोम्यम्, आनुलोम्यम् इत्युक्ते अनुकूलता। अनुकूलता अर्थस्य बोधनं कर्तव्यं चेत् क्री धातुः ट प्रत्ययः स्यात्। येषु द्योतेषु, यदि एते अर्थाः सूच्याः बोध्याः वर्तन्ते चेत् करोतेः टः स्यात्, क्री धातुः ट प्रत्ययः स्यात्। यथा यशः करोति, विद्या किं करोति? यशः करोति। यशसः कारणभूता वर्तते न वा विद्या? कारण अर्थस्य बोधनं कर्तव्यं चेत् किं भवति? क्री धातुः ट प्रत्ययः भवति। यशः इति कार्यं वर्तते, तस्य कारणत्वस्य बोधनं कर्तव्यं चेत् क्री धातुः ट प्रत्ययः। यशः करोति इति यशस्करी, यशः करोति। अलौकिकविग्रहवाक्यं भवति यशस् ङस् क्री ट, यशस् ङस् क्री ट। कर्म तु वर्तते एव यशः। अत्र किं भवति? कर्मणि इति पदम् अनुवर्तेत, तस्य अनुवृत्तिर्भविष्यति कर्मणि उपपदे सति। हेतु ताच्छिल्यम् आनुलोम्यं च इत्येतेषु किञ्चित् बोध्यं वर्तते चेत् कर्मणि उपपदे सति क्री धातुः ट प्रत्ययः स्यात् इति सूत्रस्य अर्थः। यशः इति कर्म उपपदं वर्तते, तस्मिन् उपपदे सति हेतुः, हेतु अर्थः यदि गम्यमानः चेत् क्री धातुः ट प्रत्ययः स्यात्। अतः यशस् इति कर्म वर्तते, कर्मणि कृदन्तस्य योगे षष्ठी विभक्तिर्भवति। यशस् गस् क्री ट इति अलौकिकविग्रहवाक्यं। तदनन्तरं क्री धातुः ट प्रत्यये कृते सति ट प्रत्ययस्य अकारः अवशिष्यते। सार्वधातुकार धातुकयोः सूत्रेण गुणः भवति। कर अ कर, कृदन्तं किं जातं? कर।
अनेन कृदन्तेन कर इति कृदन्तेन सह उपपदस्य समासः भवति। यशस् गस् अग्रे वर्तते कर समासः केन सूत्रेण उपपदमति उपपदमति इति सूत्रेण समासः। समासे सति प्रातिपदिक अवयवस्य सुप्रत्ययस्य लुग् भवति। यशस् कर इति स्थितिः। किन्तु इदानीं यशस् इति पूर्वपदस्य अन्ते यः सकारः वर्तते सः पदान्ते अस्ति न वा? पदस्य अन्ते किम् अन्तर्वर्तिनीं विभक्तिम् आश्रित्य यशस् इत्यस्य पदसंज्ञा भवति। प्रत्ययलोपे प्रत्ययलक्षणेन यशस् शब्दस्य पदसंज्ञा वर्तते। अतः तत्र ससजुषो रुः इति सूत्रेण रु आदेशः प्राप्तः। ससजुषो रुः सूत्रेण रेफः स्यात्। रु इति शब्दविहितः रेफः स्यात्। तस्य स्थाने खरवसानयोर् विसर्जनीयः सूत्रेण विसर्गः स्यात्। विसर्गस्य च स्थाने कः स्यात् आदेशः? सकार जिह्वामूलीयः परे वर्तते। क तस्मिन् परे सति विसर्गस्य स्थाने कः आदेशः प्राप्तः? जिह्वामूलीयः प्राप्तः न? किं तत्र सूत्रं किं वर्तते? कुप्पो कप्पौ च कुप्पो कप्पौ च इति सूत्रेण अत्र अक् भवेत् पक्षविसर्गः। किन्तु विसर्जनीयस्य सः इति सूत्रस्य प्रवृत्तिरत्र न भवेत्। सकार आदेश अत्र कदापि न स्यात्, न भवेत्। किन्तु अत्र सकार आदेश एव अभिष्टः वर्तते, अपेक्षितः अस्ति। अतः अत्र सकार आदेश विधानाय सूत्रम् अग्रिमं प्रवर्तते। ज्ञातं वा एतावत्पर्यन्तं? यशस् कर अत्र सकारस्य स्थाने विसर्गः तु अभवत् एव, किन्तु विसर्गस्य स्थाने जिह्वामूलीयं प्राप्तं। तस्य बाधं कृत्वा नित्यं सकारादेश विधानाय सूत्रमिदं प्रवर्तते। अतः क्री कमी कंस कुंभ पात्र कुशा कर्णिष्वणव्ययस्य अतः क्री कमी कंस कुंभ पात्र कुशा कर्णीष्वनव्यस्य अतः पंचमी विभक्ति एकवचनम्। क्री कमी कंस कुंभ पात्र कुशा कर्णीषु सप्तमी विभक्ति है बहुवचनम्। अनव्ययस्य षष्ठी विभक्ति एकवचनम्। अतः तपरं वर्तते अकारात् उत्तरस्य। अकारात् उत्तरस्य अव्ययस्य यः विसर्गः वर्तते, अनव्ययस्य विसर्गः यः अव्ययस्य अवयवः न वर्तते, निर् निस् दुस् दुर् तत्र यः विसर्गः भवति प्रातर् इति अव्ययम्, तस्य यः विसर्गः तस्य स्थाने सकारादेश न विधीयते सूत्रेण अनेन, अपि तु अव्यय भिन्नस्य विसर्गस्य यः विसर्गः अव्ययस्य अवयवः न वर्तते। विसर्गात्मकम् अव्ययं तु नास्ति, अतः अनव्ययस्य विसर्गस्य इत्युक्ते अव्ययस्य यः अवयवः न वर्तते, तादृशस्य विसर्गस्य स्थाने समासे सति नित्यं सकारादेशः स्यात्। ज्ञायते? यशस् कर अत्र यश तत्र अकारः वर्तते, तस्मात् परः यः विसर्गः ससजुषोरुः सूत्रेण रुः खरवसानर्विसर्जनीयः सूत्रेण यः विसर्गः सः विसर्गः अव्ययस्य विसर्गः वर्तते वा? न। अव्ययस्य अवयवात्मकः स विसर्गः नास्ति। अकारात् परः वर्तते वा? अकारात् परः वर्तते, अव्ययस्य विसर्गः नास्ति। तस्य विसर्गस्य समासे सति, इदानीं समासः तु जातः अस्ति एव, समासे सति तस्य विसर्गस्य स्थाने नित्यं सादेशः, तस्य विसर्गस्य स्थाने नित्यं सकार आदेशः स्यात्। कदा स्यात्? करोत्यादिषु परेषु इति एतेषु पदेषु परेषु सत्सु कानि कानि परे स्युः चेत् अनेन नित्यसकारादेशस्य विधानं क्रियते। क्री क्री धातुः यदि परे वर्तते, अथवा किं वर्तते कमी कंस कमीति अयमपि धातुरेव। कम धातुः वा धातुः कृदन्तं किमपि रूपं
कमुकान्तो हाँ कमुकान्तव्यो अयस्कामः तत्र भवति क्री धातुः कम धातुः कंस कुंभ पात्र कुशा करणी इति एतेषु उत्तरपदेषु सत्सु समासः यत्र जातः तत्र उत्तरपदे यदि क्री धातुर्वर्तते क्री धातोः कृदन्तं रूपं भवतु कम धातोः कृदन्तं रूपं यतः धातोः तु समासः न भवति लोके कुत्रचित् भवति धातोरपि समासः किन्तु स तु समासः केवलं किं वर्तते स्वर प्रक्रियार्थमेव भवति अन्यत् तस्य प्रयोजनं न भवति लोके अतः क्री इति धातोः कृदन्तं रूपं कम धातोः कृदन्तं रूपम् अथवा कंस कुंभ पात्र कुशा करणी सप्तसु उपपदेषु सप्तसु उत्तरपदेषु सत्सु सप्तसु अन्यतमेषु उत्तरपदेषु अन्यतमे उत्तरपदे सति किं भवति विसर्गस्य अनव्ययस्य विसर्गस्य स्थाने नित्यं सकारादेशः स्यात् इति सूत्रेण विधीयते तर्हि प्रकृतस्थले यशः कर इति आसीत् तत्र अस्य विसर्गस्य स्थाने नित्यं सकारादेशः भवति अनेन सूत्रेण सकारादेशे सति यशस्कर इति जातं ट प्रत्यय टित् वर्तते अतः स्त्रीत्वविवक्षायां टिड्ढानै द्वयसज दघ्नै मात्रच तय ठक् ठै कै क्वरपः इति सूत्रेण अत्र ङिप् प्रत्ययः भवति ङिप् प्रत्ययस्य ङि अवशिष्यते तदनन्तरं यशस्करस्य अकारस्य यस्येति च सूत्रेण लोपः भवति ईकारे तद्धिते च परे ईकारः वर्तते अत्र भसंज्ञा तु जायते एव यचिभं सूत्रेण अकारस्य लोपे सति यशस्करी इति प्रातिपदिकं सम्पद्यते यशस्करी विद्या यशसः हेतुभूता कारणत्वस्य अत्र द्योतनं वर्तते कारणस्य सूचनं कारणस्य बोधनं कर्तव्यमासीत् अतः क्री धातोः ट प्रत्ययः जातः यशस्करी विद्या जातम् अस्य सूत्रस्य यानि अन्यानि उदाहरणानि तानि तु अत्र न दत्तानि ततोपि चिन्तनीयानि अयः करोति इति अयस्करः इति भवति तत्र अयः करोति इत्युक्ते अत्र कस्मिन् अर्थे प्रत्ययः तदपि चिन्तनीयं भवेत् अयः करोति इति यस्य स्वभावः एव वर्तते लौहकारः वर्तते स तस्य स्वभावकर्ता अपि भवितुं शक्नोति कर्तारः कति वर्तन्ते त्रयः कर्तारः भवन्ति न वा तत्शीलकर्ता तद्धर्मकर्ता तत्साधुकारीकर्ता इति कर्तृत्रयम् अग्रे वयं विचारयिष्यामः शीलं वर्तते यस्य तस्य धर्मः नास्ति स सम्यक् कर्तुं जानाति इति अपि न वर्तते किन्तु तस्य स्वभावः वर्तते कस्यचित् स्वभावः वर्तते क्रीडनं कस्य स्वभावः यः कन्दुकेन क्रीडति तस्य स्वभावः वर्तते किन्तु सः बहु सम्यक् क्रीडति इति न साधुकारी नास्ति सः क्रीडकः तथा च तस्य धर्मः एव वर्तते इति अपि न केवलं तस्य स्वभावः यथा किं धर्म इति कथं चिन्तनीयं ये क्रीडकाः सन्ति तेषां ये बालकाः तेषां तु धर्म एव भवति तेषां पितरः तु क्रीडया एव धनमर्जितवन्तः अतः ते अपि किं चिन्तयन्ति अस्माकं पुत्राः अपि क्रीडकाः एव भवेयुः इति भवति न वा तेषां स धर्म एव भवति तद्धर्मकर्ता तत्शीलकर्ता तद्धर्मकर्ता तत्साधुकारीकर्ता इति त्रयः कर्तारः भवन्ति कस्यचित् स्वभावः वर्तते तर्हि स्वभाव अर्थे अत्र किं भवति क्री धातोः ट प्रत्ययः भवति अथवा तस्य यः हेतुः वर्तते यद्यपि अयसः लौहस्य हेतुर्नास्ति लौहकारः ततोपि यानि उपकरणानि निर्मितानि भवन्ति किम् अयसः तस्य स हेतुर्वर्तते न वा अतः तत्र अयो निर्मित पदार्थानां सः
हेतुः अस्ति न वा लौहकारः? अयो निर्मित लोहनिर्मित पदार्थानां लौहकार हेतुः वर्तते। अतः तत्र अयस एव हेतुः इति उक्तः गौणरूपेण। हेतुः अर्थः यदि गम्यमानः वर्तते अथवा शील अर्थः गम्यमानः वर्तते चेत् तत्र अयस्पूर्वकात् क्री धातोः ट प्रत्ययः विहितः। अयः करोति इति, अयस्करः इति क्री धातोः उदाहरणं तु अत्रापि आसीत्, अतः अस्य उदाहरणस्य आवश्यकता नासीत्। अयस्कामः, अयः कामयति इति अयस्कामः, यस्य स्वभावः वर्तते कामनाकरणम्, अयस्कामः। सकारादेशः। अयस्कंसः, अयस्कंस, कंस इत्युक्ते चषकः, लौहचषकः, चषकः, अयस्कंसः इति कंसस्य उदाहरणं। कंसे उत्तरपदे सति अनव्ययस्य विसर्गस्य स्थाने समासे नित्यं सकारादेशः भवति, उदाहरणम् अयस्कंसः। अयस्कुम्भः, अयसः यः घटः वर्तते स अयस्कुम्भः भवति। अयस्पात्रं, लौहस्य यत् पात्रं तद् अयस्पात्रं। तथा च अग्रे वर्तते अयस्कर्णी, अयस्कुशा, पूर्वं कुशा अपि वर्तते, अयस्कुशा, अयस्कर्णी, एतानि उदाहरणानि अत्र चिन्तनीयानि। अभवत् एतत् यशस्करी। हेतुः अर्थः यदि बोध्यः वर्तते चेत् क्री धातोः ट प्रत्ययः जातः, अस्य उदाहरणम् अस्माभिः चिन्तितम्। तत्रैव सकारादेशविधानाय सूत्रम् अन्यत् मध्ये प्रविष्टं। पुनः क्रियो हेतु ताच्छिल्यानुलोमेषु अस्मिन् सूत्रे आगच्छन्तु। द्वितीयः अर्थः कः वर्तते? ताच्छिल्यम् इत्युक्ते स्वभावः। स्वभावार्थस्य यदि बोधनं कर्तव्यं चेत् कर्मणि उपपदे सति क्री धातोः ट प्रत्ययः स्यात्। श्राद्धं करोति, श्राद्धं करोति इत्युक्ते श्राद्धकरणं यस्य स्वभावः वर्तते, यत् श्रद्धया क्रियते तत् श्राद्धं। ये अस्माकं मृताः पित्रादयः तान् उद्दिश्य यत् क्रिया क्रियते, या क्रिया क्रियते, ब्राह्मणेभ्यः धनादिकं भोजनम् इत्यादिकं दीयते, तद्भवति श्राद्धं। श्राद्धकरणं यस्य स्वभावः वर्तते, यत्र तत्र गच्छति तत्र श्राद्धमेव करोति। स्वभाव अर्थस्य यदि बोधनं कर्तव्यं चेत् क्री धातोः ट प्रत्ययः भवति। श्रद्धया दीयते इति श्राद्धम् इति व्युत्पत्त्या तु यत् किमपि श्रद्धया दीयते चेत् श्राद्धं। तत्र रूढमपि भवति न वा पदं, तत् योगरूढं वर्तते। पङ्कज जायते इति पङ्कजः इत्युक्ते पङ्कात् यत् किमपि जायते तत् सर्वं पङ्कजपदेन उच्यते वा? कमलमेव, तत्र तत्पदं रूढमपि भवति। अतः सः एव अर्थः तत्र ग्रहणीयः। श्रद्धया यत्किमपि दाने सति तत् श्राद्धपदवाच्यं न भवति, केवलं पितॄन् उद्दिश्य यत् दीयते तदेव भवति श्राद्धं, तद् दातव्यं भवति तेषां कृते। यदि वयम् अत्र यच्छामः चेत् तानि वस्तूनि ते तत्र प्राप्नुवन्ति। ब्राह्मणेभ्यः अत्र छत्रं दीयते, तत्र यदा वृष्टिर्भवति, वृश्चिकानां वृष्टिर्भवति, तत्र भयङ्करा वृष्टिर्वर्तते गमनसमये, गमनकाले। तत्र यदि वयम् अत्र छत्रं न यच्छामः तर्हि तत्र ते छत्रं न प्राप्नुवन्ति। उष्णः आतपः वर्तते, यदि अत्र छत्रं दीयते तदा यमस्य किङ्कराः तत्र अस्माकं यः मृतः तस्मै अपि छत्रं यच्छन्ति, तदा सः चलति, तर्हि स आशीर्वचांसि यच्छति, भो मम ये वर्तन्ते पुत्रादयः तैः बहु सम्यक् कार्यं कृतं, मम कृते छत्रं प्रेषितं। यमस्य किङ्कराः वदन्ति, गृहाण तव पुत्रैः छत्रं दत्तमस्ति, स्वीकुरु। यदि गोमातुः दानं क्रियते तर्हि वैतरणी नदी वर्तते मध्ये मार्गे, गम्भीरा सा नदीर्वर्तते, गभीरा। तदा तेन मार्गेण यदा गमनं कर्तव्यं भवति तदा भयङ्करा सा नदी वर्तते। सः तत्र मज्जितः भवति, उपरिष्टात् ते दण्डेन अपि ताडयन्ति, बह्वी पीडा भवति।
तदा यः कोऽपि गौदानं कृतवान् अस्ति गोदानं, तदा तत्र गौः आगच्छति। यां गां सः दत्तवान् वा तस्य तम् उद्दिश्य तस्य पुत्रादयः दत्तवन्तः, तदा तस्याः गोः पुच्छं स्वीकृत्य स वैतरणितः पारः भवति, पारं गच्छति, परतीरं गच्छति। अत्र यद् वयं यच्छामः तत्र उष्णता वर्तते चेत् यदि पादत्राणं दीयते तदा यमस्य किङ्करः तस्मै अपि पादत्राणं यच्छन्ति इति वर्तते। श्राद्धं तस्य अपि महिमा वर्तते, माहात्म्यं तस्य बहु वर्तते। श्राद्धं करोति इति श्राद्धकरः। स्वभाव अर्थस्य यदि बोधनं कर्तव्यं चेत् कर्मणि उपपदे सति क्री धातोः ट प्रत्ययः स्यात्, श्राद्धकरः। द्वितीयस्य उदाहरणं। तृतीयस्य उदाहरणं वचनकरः। यः अनुकूलः वर्तते। अनुकूलः इत्युक्ते अस्माकं यः स्वामी वर्तते तस्य चित्तस्य अनुकरणं। सः किं वदति तदेव अहं करोमि इति न, तस्य मनसि कः विचारः वर्तते, तस्य विचारम् अनुमाय एव यः करोति, कार्यं करोति। कथनस्य आवश्यकता नास्ति। एकस्मिन् दिने किमपि कार्यं यस्मिन् समये उक्तं, अपरस्मिन् दिने तस्मिन् समये सः तदेव कार्यं करोति, सः भवति सेवकः, अनुकरः। तस्य अर्थः केवलं कथने सति कार्यं करोति, सः उक्तकारी तु मध्यमः। त्रयः पुत्राः भवन्ति, तन्मध्ये प्रथमः वर्तते यः श्लोकः एव वर्तते, नास्ति इदानीं मम स्मरणे, प्रोक्तकारी तु मध्यमः इति। यः पुत्रः पितुः वचनात् पूर्वमेव कार्यं करोति, तस्य किं वर्तते अभिरुचिं दृष्ट्वा पूर्वमेव यः कश्चन पुत्रः शिष्यः वा कार्यं करोति वा पत्नी कार्यं करोति चेत् सः शिष्यः, सा पत्नी, सः पुत्रः उत्कृष्टः पुत्रः इति उच्यते शास्त्रे। द्वितीयः पुत्रः भवति प्रोक्तकारी। यदि पिता वदति रे बालक पठनं कुरु, तर्हि पठनं करोति। रे बालक जलम् आनय, तर्हि आनयति। रे बालक एतत् कार्यं कुरु, एतत् तत्र नय, तस्मात् धनम् आनय इति उक्ते सति यः कार्यं करोति सः भवति मध्यमः। यश्च तृतीयः वर्तते उक्त्वापि न करोति, सः पुत्रः नास्ति, अपि तु सः पितुः उच्चरितं वर्तते, इत्युक्ते विष्ठा वर्तते सः पितुः इति तत्र उक्तमस्ति। कथनस्य कः अभिप्रायः मम? वचनकरः इति एतं शब्दं मनसि कृत्य अहम् उक्तवान्। अनुकूलता इत्युक्ते भवति अनुकरणं, स्वामिनः अनुकरणं, पितुः मातुः वा अनुकरणं, गुरोः अनुकरणं, पत्युः अनुकरणं। वचनं करोति इति वचनकरः, वचनं पालयति। स्वामी यद् वदति तदेव करोति, अन्यत् न चिन्तयति किं भवेत् किं न भवेत् इति। रामदास स्वामिनः शिष्यः यथा कल्याणः आसीत्, यस्मिन् काष्ठे किं शाखायां सः उपविष्टवान् अस्ति, तामेव शाखाम् आचार्यः रामदास स्वामीवर्यः उक्तवान् कर्तयतु कुठारेण। सः तत्रैव उपविष्टवान्। यदा सः तस्या शाखाया कर्तनं करिष्यति चेत् सः अधः पतिष्यति। अधः वर्तते कूपः, भयङ्करकूपः वर्तते, अन्धकूपः, कण्टकाः यत्र सन्ति, विषमयं जलं वर्तते वा सर्पादयः अपि यत्र वर्तन्ते, तादृशः कूपः। तस्य कूपस्य उपरि या शाखा, तां शाखां कर्तयतु इति आचार्यः आदिष्टवान्। सः तत्र उपरि गतवान्, यस्यां शाखायां सः उपविष्टः तामेव शाखां सः कर्तितवान् वा तस्याः शाखायाः कर्तनम् आरब्धवान्। अन्ये शिष्याः उक्तवन्तः अयमस्ति मूर्खः, अयं तु मरिष्यति एव अद्य निश्चयेन एव, किन्तु सः तु गुरोः आज्ञायाः पालनं कुर्वन् आसीत्। तदा किं, शाखायाः कर्तनं यदा जातं, सा शाखा यदा अधः पतिता, तया शाखया सह कल्याणः अपि कूपे पतितः अभवत्। तदा शिष्याः स्वनेत्रे पिहितवन्तः, इदानीं नेत्राणि पिहितवन्तः, इदानीम् अयं मृतवान् इति चिन्तयित्वा, किन्तु सः कथं मरणं प्राप्स्यति,
यः गुरोः आज्ञापालकः वर्तते सः मरिष्यति वा एतावता शीघ्रेण। भगवान् श्रीरामः तत्र अधः आगतवान्, उपरि एव गृहीतवान् तं। भगवतः प्रभुरामचन्द्रस्य साक्षात्कारः तं प्रति जातः। सः भगवतः दर्शनं कृतवान्, उपरि आगतवान्, भगवान् एव आनीतवान्। अन्ये शिष्याः न दृष्टवन्तः, किन्तु आचार्यः दर्शनं कृतवान्, कल्याणश्च दर्शनं कृतवान्। तस्य नाम अपरम् आसीत् पूर्वं, किन्तु तस्य कल्याणम् अभवत्, अतः स्वामीवर्यः तस्य नामकरणं कृतवान् कल्याण। कल्याणस्वामी कल्याणस्वामी इति वदन्ति स्म। एतद् भवति अनुकरणम्, अन्यत् विचारः न कर्तव्यः तत्र। आचार्यः किं तत्र परीक्षामपि गृहीतवान्, रे बालकः, त्वं मम कथनेन शाखां कर्तितवान्, यदि तव मृत्युः भवेत् स्यात् चेत्। सः रोदनं कृत्वा उक्तवान्, भो गुरो, इतः पूर्वम् अपि कदाचित् गुरोः आज्ञां पालयित्वा कश्चन पतितः जातः वा? इदानीं पूर्वं कदापि गुरोः आज्ञापालनेन कोऽपि न पतितः, तर्हि अहं कथं पतितः भविष्यामि? मम पतनं, मम मृत्युः कथं भविष्यति इति सः उक्तवान्। सर्वे मत्सरं कुर्वन्ति स्म, आचार्यः अस्मिन्नेव अधिकं किमर्थं स्निह्यति इति। तदा आचार्येण एतादृशीं घटनां एतत् प्रदर्शितम्, अयम् एतादृशः वर्तते, आज्ञापालकः एतावान् अस्ति, अतः अहम् अस्मिन् स्निह्यामि इति। वचनकरः, वचनं करोति इति वचनकरः। अत्र अनुकूलता अर्थे अस्मिन् अर्थे गम्यमाने सति क्री धातोः ट प्रत्ययः कृतः। वचनं करोति इति वचनकरः अनर्थकरं वर्तते, यथा किमपि वचनं पालयति। वचनं यः पालयति स वचनकरः। शोककरी कन्या, काचन कन्या वर्तते। साम्प्रतम् अधुनातने काले याः कन्याः स्वच्छन्दतया विचरन्ति, अत्र रात्रौ वयम् इतस्ततः पश्यामः, ऋषिकेशे अपि कुतः अपि आगच्छन्ति, केनचित् सह अटनं कुर्वन्ति। एतादृश्यः याः कन्याः वर्तन्ते, ताः पितॄणां कृते किम् उत्पादयन्ति? शोकम् उत्पादयन्ति। अतः शोककरी वर्तते इयं कन्या, शोककर्यः एताः कन्याः। पुष्टिकरम् औषधम्, शोककरी इत्यत्र किं वर्तते? हेतु अर्थे भवति अत्र क्री धातोः ट प्रत्ययः। पुष्टिकरम् औषधम् अत्रापि वर्तते हेत्वार्थे एव। पुष्टिकरणं यस्य स्वभावः इति अपि कर्तुं शक्यते। पुष्टिकरम् औषधम्। अनर्थकरम् आलस्यम्, अनर्थं करोति, आलस्यस्य स्वभावः एव वर्तते अनर्थकरणम्, आलस्यं वयं कुर्मः। निद्राग्रहणं भिन्नम्, आलस्यं भिन्नं भवति। उन्नतिकरः सज्जनसङ्गः, महापुरुषाणां सङ्गः कीदृशः वर्तते? उन्नतिकरः इति। तत्र वर्तते उदाहरणानि इतोपि। स्वभावार्थे अपि तापकरः, तापं करोति इति तापकरः। सूर्यः आह्लादकरी, आह्लादं करोति यः सा आह्लादकरी पुत्री वर्तते, आह्लादकरी। दयाकरः, दयाकरणं यस्य स्वभावः सः दयाकरः, स्वभावार्थे भवति दयालुः, दयाकरः। एजेः खश्, एजेः पंचमी विभक्ते एकवचनं, खश् इति प्रथमा विभक्तेः एकवचनं। ण्यन्तात् एजेः, णिच् प्रत्ययान्तात् एज्रि कंपणे धातोः खश् प्रत्ययः स्यात्। निजन्तात् एज्रि कंपणे धातोः खश् प्रत्ययः स्यात्। कर्मणि इति पदम् अत्रापि अनुवर्तते। कर्मणि उपपदे सति ण्यन्तात् एज्रि कंपणे धातोः खश् प्रत्ययः स्यात्। उदाहरणं जनम एजयति, जनम एजयति, कंपयति, भयम् उत्पादयति इति अर्थः। अत्र जनम भयम् उत्पादयति तु न भवेत्, जनानां भयम् उत्पादयति, ततोपि चालयति, जनम चालयति, जनम कंपयति। सः जनमेजयः शत्रुजनान् कंपयति, कंपनं भवति तं दृष्ट्वा एव। यथा परशुरामवर्यः आगतवान् जनकस्य सभायां, यदा प्रभुरामचन्द्रः धनुर्भङ्गं कृतवान्, तस्मिन् काले सर्वे राजानः ते कथं कम्पायमानाः जाताः। इदानीम् अयम् एकस्य कारणेन सर्वेषां ध्वंसं न कुर्यात् इति।
एतस्मात् पूर्वम् 21वारं क्षत्रियाणां विनाशं कृतवान्, इदानीं कदाचन 22वारं भवेत् वा क्षत्रियाणां ध्वंसः इति एतत् चिन्तया सर्वे क्षत्रियाः भयभीताः जाताः, कम्पनम् आरब्धं सर्वेषु। परश्वः एव जातः न वा श्रीरामविवाहः, तस्मिन् समये धनुर्भङ्गस्य काले सर्वे कम्पिताः। अरे बाप तत्र पदं निर्मितम् अस्ति राजेश्वरानन्दवर्यैः। परशुरामवर्यः यदा आगतवन्तः तदा कीदृशी स्थितिर्जाता तस्मिन् पदे तैः लिखितं तस्मिन् पदे सुन्दरं पदं वर्तते। गीतरामायणं तु अहं तेषां न, तैः बहूनि पदानि लिखितानि राजेश्वरानन्दवर्यैः। येषां शरीरं 4-5 वर्षेभ्यः प्राक् एव समाप्तं। तैः बहूनि पदानि लिखितानि सन्ति। तेषाम् अस्ति एकं पदं, किं तत्र वर्तते? संस्कृतभाषायां न संस्कृतभाषायां किम्? अरे बाप सब भूप उठे काप इति किमपि तत्र न स्मर्यते मया। बहु पूर्वम् अहं श्रुतवान् तेषां कथायां। कीदृशः प्रसङ्गः वा कीदृशी स्थितिर्जाता। प्रभुरामचन्द्र विवाहस्य प्रसङ्गं ते वर्णितवन्तः तस्मिन् काले परशुरामस्य आगमनानन्तरं का स्थितिः तत्र इति तस्याः स्थितेः वर्णनं तस्मिन् कृतम् अस्ति। सर्वे राजाः भीताः, जनकः अपि भीतः, किन्तु केवलं प्रभुरामचन्द्रः लक्ष्मणश्च एतौ न भीतौ, भीतवान्ये सर्वे भीताः। एतावत् पर्यन्तं भाषणं वर्तते वा तत्र कथनं वर्तते। विश्वामित्रवर्य अपि भीतवान्। एतदर्थं भीतवान् यतः एतौ मम शिष्यौ, तन्मध्येपि प्रियतमः शिष्यः वर्तते रामचन्द्रः, तेन धनुर्भङ्गः कृतः। कदाचन परशुरामः क्रुद्धः न भवेत्। रामचन्द्रः अस्ति शूरवीरः, किन्तु अयमस्ति परशुरामः, अयं तु विशिष्टः वर्तते न। अयं केवलं रामः, अयमस्ति परशुराम इति रामायणे उक्तमपि। किं तत्र मानसे, मम नाम तु केवलं रामः, भवतः नाम तु परशुना सह रामः वर्तते। अतः मम अपेक्षया भवन्तः सर्वथा श्रेष्ठा एव। अहं क्षत्रिय, भवान् ब्राह्मणः, अहं तु बालकः, भवान् तु वृद्धः, अहं तु केवलं रामः, भवान् तु परशुरामः इति प्रभुरामचन्द्रः सौम्यतया भाषणं कुर्वन् आसीत्। किन्तु परशुरामः तु बहु उग्रतया भाषणं कुर्वन् आसीत्। तदा लक्ष्मणः हितं न सोढवान्, अस्य सहनं न कृतवान्, मध्ये एव भाषणम् आरब्धवान्। एतादृशाः धनुष्याः अस्माभिः बाल्यकाले बहवः भञ्जिताः। अत्रैव भवतः का प्रीतिर्वर्तते। यदि धनुष्याः एव अपेक्षितः तर्हि वयं यच्छामः इतोपि 10-15 वा यावन्तः धनुषाः अपेक्षितः। सः इतोपि क्रुद्धवान्। प्रसङ्गः कः वर्तते, अस्माकं विचारः कः प्रचलन् आसीत्। जनं कम्पयति, अस्मिन् अर्थे अहम् उक्तवान् जनम् एजयति, जनम् एजयति। अयं वर्तते लौकिकविग्रहः। जनाङ्गस् एजि खश्, एजि खश्, खश् प्रत्ययस्य अ अवशिष्यते। लशक्व तद्धिते सूत्रेण खकारस्य संज्ञा, हलन्त्यं सूत्रेण शकारस्य संज्ञा, अकार अवशिष्टः। एजि अ, एजि अ, अत्र किं भवति? खश् प्रत्यय षित् वर्तते। षित्वात् कर्तरि शप् सूत्रेण मध्ये शप् भवति, भवति न वा? एजि अ, खश् प्रत्ययस्य पुनः अ, एजि अ अ इति स्थितिः। किन्तु यः शप् वर्तते सप्पित् अस्ति, अतः सार्वधातुकार धातुकयोः सूत्रेण गुणः भवति। एजे, एचे एचो यवायावः सूत्रेण अवादेशः भवति। एजय, शप प्रत्ययस्य आकारः एजय, पुनः खश् प्रत्ययस्य आकारेण सह अतो गुणे पररूपं भवति। एजय, कृदन्तं किं जातम्? एजय, एजय इति कृदन्तं। किं प्रत्ययान्तं कृदन्तमिदं? खश् प्रत्ययान्तं कृदन्तं। खश् प्रत्यय खित् वर्तते। खश् प्रत्यय कीदृश वर्तते? खित्, खकार सीत् संज्ञा, यस्मिन् प्रत्यये स प्रत्ययः खित्, खित् प्रत्ययः। एजय इति किं वर्तते? खिदन्तं।
एजय इति कृदन्तं कीदृशं खिदन्तं खित् किं खश प्रत्यय खश प्रत्यय खित् खिदन्ता खिदन्तं किम् एजय प्रत्यय एजय इति कृदन्तं खिदन्तं एजय इति कृदन्तं खिदन्तं वर्तते खिदन्ते परे सति खिदन्तं यदि परे वर्तते चेत् अजन्तस्य मुमागमः स्यात् अजन्तस्य मुमागम विधानाय पूर्वं वर्तते न जनङ्गस् एजय जनङ्गस् एजय समासः भवति प्रातिपदिक संज्ञकस्य सुपः लुग् भवति तर्हि स्थितिर्वर्तते जन एजय इदानीम् उत्तरपदं किं वर्तते एजय तत् खिदन्तम् उत्तरपदं खिदन्ते उत्तरपदे सति अजन्तस्य मुमागम विधानाय सूत्रमिदं प्रवर्तते अरुर्द्विषदजन्तस्य मुम् अरुरुद्विषदजन्तस्य मुम् अरुर्द्विषदजन्तस्य मुम् अरुर्द्विषदजन्तस्य मुम् अरुर्द्विषदजन्तस्य षष्ठीविभक्तेः एकवचनं मुम् इति प्रथमायाः एकवचनम् आरुष शब्दः वर्तते मर्म अस्मिन् अर्थे अरुः मर्म वर्तते यदा कश्चन एतादृशं भाषणं करोति यत् हृदये सङ्घटितं भवति वेदना भवति हृदये तद् भाषणं भवति तत् मर्म घातकं यद् वर्तते वा मर्म इति अर्थः वर्तते अस्य आरुषशब्दस्य मर्मार्थः वर्तते मर्म जानाति वा यत् किमपि महत्त्वपूर्णं यद् शरीरे अङ्गं वर्तते यस्मिन् घाते सति शरीरं नष्टं भवति मृतं भवति तद्यदङ्गं मर्मस्थानं वदामः न मर्मस्थानानि शिरसि यथा कश्चन प्रहारं करोति तर्हि स शीघ्रमेव मरणं प्राप्नोति उदरे प्रहारं करोति कानिचन स्थानानि वर्तन्ते मर्मस्थानानि शीघ्रं ये जानन्ति न वा ते किं तत्र एकनिमेषपर्यन्तमपि न समयं गृह्णाति मारणाय कस्यचित् मृत्यर्थं केचन एतादृशाः वर्तन्ते निमेषात् प्रागेव मनुष्यं मारयितुं सक्षमाः सन्ति शस्त्रेण विना ये मर्मस्थानानि जानन्ति अस्तु तद् अरुषशब्दस्य अर्थः वर्तते मर्म द्विषत् तथा च अजन्तः अरुः च द्विषत् च अजन्तश्च इति एतेषां समाहारः अरुर्द्विषदजन्तं तस्य अरुर्द्विषदजन्तस्य द्विषत् इति एव शत्रुः अर्थः वर्तते यः द्वेषं करोति सः भवति द्वेष्टि इति द्विषत् क्षत्रिप्रत्यये कृते सति द्विषत् भवति वा एतादृश अन्यः प्रत्ययः तत्र कर्तव्यः द्विषधातुः अरुष् इति प्रातिपदिकम् अरुषः द्विषतः अजन्तस्य च मुमागमः स्यात् अरुषशब्दस्य द्विषतशब्दस्य अजन्तस्य च मुमागमः स्यात् कदा स्यात् खिदन्ते उत्तरपदे सति खिदन्ते उत्तरपदे परे सति किन्तु अव्ययस्य मुमागमः न भवति खिदन्तम् उत्तरपदं वर्तते किन्तु पूर्वपदं यदि अव्ययं स्यात् तच्च अजन्तमपि स्यात् ततोपि तस्य मुमागमः न भवति इति अत्र निषिध्यते प्रकृतस्थले जन इति पूर्वपदं तत् जन इति पूर्वपदम् अजन्तम् अस्ति वा जन इति उपपदम् अजन्तं वर्तते वर्तते अतः तस्य प्रकृतेन सूत्रेण मुमागमः भवति खिदन्तम् उत्तरपदं वर्तते एजय मुमागमः भवति कस्य मुमागमः भवति अजन्तं यत् पूर्वपदं तस्य मुमागमः कुत्र भवति मिदचोन्त्यात् परः अन्तिम अचः परः भवति जन इत्यत्र यः अकारः अन्तिमः नकारोत्तरवर्ती अकारः तस्मात् परः तस्यैव अन्तिमः अवयवः मुम् भवति मुम् इत्युक्ते केवलं मकारः जनम् अग्रे वर्तते एजय जनमे जय लिखितं तत्र षित्वात् शपादिः खष् प्रत्यये षित् वर्तते तेन अत्र शप भवति आदिना गुणोऽपि भवति एजय इति रूपसिद्ध्यर्थं शप भवति अतः गुणोऽपि भवति एजय इति रूपं भवति खिदन्तं कृदन्तं
ज्ञायते वा एतत्? जी। तर्हि जनशब्दस्य मुमागमे सति रूपं सिद्धं भवति जनमे जय। सु प्रत्यये कृते सति जनमे जयः, जनमे जयति इति जनमे जयः। तस्य अरुष शब्दस्य उदाहरणं वर्तते अरुषं तुदति, अरुषं मर्मस्थानं तुदति पीडयति इति अरुन्तुदः। अरुषं तुदति इति अरुन्तुदः, तुदभ्यथने। अरुष गस् तुद धातुः खश् प्रत्यये भवति। खश् प्रत्ययस्य आकारः अवशिष्यते, मध्ये तुदादिभ्यः शः इति शविकरणं भवति, अतः अत्र गुणोऽपि न भवति। तुद इति खश् प्रत्ययान्तं कृदन्तं किं भवति? तुद, तुद धातुः खश् मध्ये शप् न भवति, श मध्ये किं विकरणं भवति? श विकरणस्य आकारः अवशिष्टः। तुद खश् प्रत्ययान्तं कृदन्तं किं? तुद। पूर्वं वर्तते अरुष गस् इति कर्म उपपदम्, तस्य तुद इति खिदन्तेन सह समासे सति प्रातिपदिक संज्ञकस्य सुपः लुक् भवति। लुकि सति अरुष तुद का स्थितिर्वर्तते? अरुष तुद। तत्र यः अरुष वर्तते षकारः, सः सकारात् उत्पन्नः, सः सकारात् उत्पन्नः वर्तते। ते आदिश प्रत्ययोः इति सूत्रेण तत्र षत्वं जातमस्ति, अतः तत्र किं भवति? अस्तु, तस्य विचारं वयम् अनन्तरं कुर्मः। अरुष शब्दः वर्तते, अरुष अत्र मुमागमः भवति प्रकृतेन सूत्रेण। तुद इति खिदन्ते उत्तरपदे सति किं भवति? आरुष शब्दस्य मुमागमः भवति। आरुष शब्दस्य मुमागमः कुत्र भवेत्? षकारात् प्राक्। आरुष इत्यत्र षकारात् पूर्वम् उकारात् अनन्तरं। तर्हि स्थितिर्वर्तते अरुम्, अरुं श, अरुं श, षकारः अग्रे वर्तते तुद। जातम्? इदानीं पश्यतु, अरुं श इत्यत्र एतद् यत् पदं वर्तते तस्य पदसंज्ञा अस्ति न वा? पूर्वपदस्य अस्ति। संयोगान्तं पदम् एतद् वर्तते, अतः संयोगान्तस्य लोपः इति सूत्रेण अन्तिमस्य सकारस्य लोपः भवति। स सकार एव वर्तते। संयोगान्तस्य लोपः इति सूत्रदृष्ट्या स षकारः नास्ति, अपि तु सकारः। सकारस्य लोपः भवति। लोपे सति अरुं तुद, मकारस्य मोनुस्वारः सूत्रेण अनुस्वारः भवति। अनुस्वारस्य यै परस्न वापदान्तस्य सूत्रेण तत्र परसवर्णे सति अरुन्तुदः इति रूपं सिद्ध्यति। अरुषं तुदति इति अरुन्तुदः। तथैव द्विषन्तं, द्विषत्, द्विषन् द्विषन्तौ द्विषन्त, द्विषन्तं, द्विषन्तं तपति तापयति इति द्विषन्तपः। अत्र खच् प्रत्यय विधानाय सूत्रं वर्तते द्विषत् परयोस्तापेः। द्विषत् उपपदे सति तप धातुः खच् प्रत्यय भवति। खच् प्रत्यय कृते सति तप खच्, खच् प्रत्ययस्य आकारः अवशिष्टः। तप धातुः खच् प्रत्यय मेलयित्वा तप इति भवति। तप पूर्वं वर्तते द्विषत्, विभक्ते लुक् भवति, द्विषत् तप, द्विषत् तप। अत्र मुमागमः भवति प्रकृतेन सूत्रेण। द्विषं त तप, अत्रापि संयोगान्तस्य लोपः सूत्रेण तकारस्य लोपः भवति। द्विषं मकारस्य स्थाने मोनुस्वारः वापदान्तस्य सूत्रेण परः सवर्णे सति, वैकल्पिक परः सवर्णे सति द्विषन्तपः। द्विषन्तं तापयति इति द्विषन्तपः, यः शत्रून् तापयति स द्विषन्तपः भवति। अग्रे तथैव वर्तते वद धातुः खच् प्रत्ययः विहितः वर्तते। प्रियवशे वदः खच्, प्रियवशे सप्तमी विभक्ते एकवचनं, वदः पंचमी विभक्ते एकवचनं, खच् इति प्रथमा विभक्तेः प्रिय, प्रिय इति उपपदे सति, वश इति उपपदे सति वद धातुः खच् प्रत्ययः स्यात्। प्रियं वदति इति विग्रहवाक्यं। प्रियंगस् वद खच्, खच् प्रत्ययस्य आकारः अवशिष्यते। आकारं मेलयित्वा वद भवति। कृदन्तं किं? वद। वद इति खिदन्ते उत्तरपदे सति प्रिय इति अजन्तं यत् पूर्वपदं तस्य मुमागमः भवति।
तस्य मुमागमस्य अन्तिमस्य मकारस्य स्थाने अनुस्वारः भवति मूनुस्वारसूत्रेण प्रियं वदः परसवर्णः न भवति ययि प्रत्याहारेण आगच्छति वकारः प्रियं वदति इति प्रियं वदः इत्थमेव वशं वदति इति वशं वदः यः अधीनः वर्तते सः भवति वशं वदः। हाँ, भवान् यत् पृष्टवान् तत्र द्विषत् इति शब्दे द्विषो मित्रे इति सूत्रेण क्षत्रिप्रत्ययः जातः अस्ति। द्विषो मित्रे तृतीयाध्यायस्य द्वितीयपादस्य 31+100 सूत्रमिदम्। अस्तु, वशं वदति इति वशं वदः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।